श्रीकृष्णचन्द्राष्टकम्। वनपुवी विहरन्तौ तचविं वर्णायन्तौ सुह्यदमनुसारन्तौ दुर्ह्यदं सुदयन्तौ उपयमुनामजन्तौ वेणुनाथं सृजन्तौ वाजा हृदयहसन्तौ रामकृष्णौ लसन्तौ कालयसीपवीरितं नैव सेतपुरिफोतिं यमक्रूदनिक्रूहीतिं तर्हि कृत्वा विनीतिं जहिः मुहरनीतिं जयमानप्रतिदं गुरु मधुरिमृगीतिं रे मनोमध्यगीतिं द्विपापरिवृदधन्तं यः समुत्पाद्य सन्तं सतसि परिभवन्तं लीलयाहण्ड सन्तं स्वजनमसुगयन्तं कमसमरातप्रमन्तं सकलहृतिवसन्तं सिन्द्रयमि प्रभुं तं करद्रुतनवनीताः सेयदस्तस्य पीठः पशु पगनपरिताः श्रीयसो तुग्रहीताः निखिलानि गमगितः कलामयद्यपीठः कनकासुधुपवीदाः श्रीसुखादिप्रदितिताः सकलजनानियनन्द कोसमुहाननुगन्धा व्रजविलासदानन्दवीरुकेषु रन्त असुरनिगरहन्त चक्रगवमन्त जयति विजयानन्द वेदमार्गफीमन्त सुकृतिविहितसेवा निर्जितनेकदेव भवविधिकृतमेव प्रणीतमे शेषदेवः स्मयन्ति वासुदेवा गोकुलं यं मुदे वा भवसा यदुदेवः सर्वदा वासुदेवाः करकजातृदाशैले प्रोल्लसंपिटशैले रुचिरनवगणपे गणपे सोपाने पद्मनाभे। विकसकुसुमापुञ्जे सोपमने निगुञ्जे स्थितवती गुरुसेताः प्रीतिमन्यत्र नेतः छायावसिरासे पट्टदसामसराभासे नवगतनिजारूपे शुष्टकर्मण्यपुपो सुकृतकृतिविहीने श्रीहरे भक्तिहेने मायीकृताय समन्तौ केवले दिनजन्तौ इति श्रीकृष्णचन्द्राष्टकं सम्पूर्णम्।